हरिमीडे स्तोत्रम्। स्तोष्ये भक्त्या विष्णुमनादिं जगदादिं यस्मिन्नेतत् संसृतिचक्रं भवतीत्थं यस्मिन् दृष्टे नश्यति तत् संसृतिचक्रं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे। यस्यैकांशादित्थमशेषं जगदेतत् प्रादुर्भूतं येन पिनद्धं पुनरित्थं येन व्याप्तं येन विबुद्धं सुखदुःखैः तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे। सर्वज्ञो यो यच्च हि सर्वः सकलो यो यच्चानन्दोऽनन्तगुणो यो गुणधामा यश्चाव्यक्तो व्यस्तसमस्तः सदसद्यः तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे। यस्मादन्यन्नास्त्यपि नैवं परमार्थं दृश्यादन्यो निर्विषयज्ञानमयत्वात् ज्ञातृज्ञानज्ञेयविहीनोऽपि सदाज्ञः तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे। आचार्येभ्यो लब्धसुसूक्ष्माच्युततत्त्वाः वैराग्येणाभ्यासबलात् चैव दृढिम्ना भक्तैकाग्रध्यानपरायं विदुरीशं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे। प्राणानायं व्योमिति चित्तं हृदि रुद्ध्वा नान्यत् स्मृत्वा तत्पुनरत्रैव विलाप्य क्षीणे चित्ते भादृशिरस्मीति विदुर्यं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे। यं ब्रह्माख्यं देवमनन्यं परिपूर्णं हृत्स्थं भक्तैर्लभ्यमजं सूक्ष्ममतर्क्यं ध्यात्वात्मस्थं ब्रह्मविदोऽयं विदुरीशं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे। मात्रातीतं स्वात्मविकासात्मविबोधं ज्ञेयातीतं ज्ञानमयं हृद्युपलभ्य भावग्राह्यानन्दमनन्यं च विदुर्यं
तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे यद्यद्वेद्यं वस्तु सतत्वं विषयाख्यं तत्तद्ब्रह्मैवेति विदित्वा तदहं च ध्यायन्त्येवं यं सनकाद्यामुनयोजं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे यद्यद्वेद्यं तत्तदहं नेति विहाय स्वात्मज्योतिर्ज्ञानमयानन्दमवाप्य तस्मिन्नस्मीत्यात्मविदोऽयं विदुरीशं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे हित्वा हित्वा दृश्यमशेषं सविकल्पं मत्वाशिष्टं भादृशिमात्रं गगनाभं त्यक्त्वा देहं यं प्रविशन्त्यच्युतभक्ताः तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे सर्वत्रास्ते सर्वशरीरी न च सर्वः सर्वं वेत्त्येवेह वेत्ति च सर्वः सर्वत्रान्तर्यामि तयेत्थं यमयन् यः तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे सर्वं दृष्ट्वा स्वात्मनि युक्त्या जगदेतत् दृष्ट्वात्मानं चैवमजं सर्वजनेषु सर्वात्मैकोऽस्मीति विदुर्यं जनहृत्स्थं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे सर्वत्रैकः पश्यति जिघ्रत्यथ भुङ्क्ते स्रष्टा श्रोता बुध्यति चेत्याहुरिमं यं साक्षी चास्ते कर्तृषु पश्यन्निति चान्ये तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे पश्यन् शृण्वन्नत्र विजानन् रसयन् संजिग्रद् बिभ्रद् देहमिमं जीवतयेत्थम् इत्यात्मानं यं विदुरीशं विषयज्ञं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे जाग्रद्दृष्ट्वा स्थूलपदार्थानथ मायां दृष्ट्वा स्वप्नेथापि सुषुप्तौ सुखनिद्रा इत्यात्मानं वीक्ष्य मुदास्ते चतुरीये तं संसारध्वान्तविनाशं
हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे पश्यन् शुद्धोऽप्यक्षर एको गुणभेदात् नानाकारान् स्फाटिकवत् भाति विचित्रः भिन्नश्चिन्नश्चायमजः कर्मफलैर्यः तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे ब्रह्मा विष्णुरुद्रहुताशौ रविचन्द्रौ इन्द्रो वायुर्यज्ञ इतीत्थं परिकल्प्य एकं सन्तं यं बहुधाहुर्मतिभेदात् तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे सत्यं ज्ञानं शुद्धमनन्तं व्यतिरेक्तं शान्तं गूढं निष्कलमानन्दमनन्यम् इत्याहादौ यं वरुणोऽसौ भृगवेजं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे कोशानेतान् पञ्चरसादीनतिहाय ब्रह्मास्मीति स्वात्मनि निश्चित्य दृशिस्तं पित्राशिष्टो वेदभृगुर्यं यजुरन्ते तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे येनाविष्टो यस्य च शक्त्या यदधीनः क्षेत्रज्ञोऽयं कारयिता जन्तुषु कर्तुः कर्ता भोक्तात्मात्र हि यच्चक्त्यधिरूढः तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे सृष्ट्वा सर्वं स्वात्मतयैवेत्थमतर्क्यं व्याप्याथान्तः कृत्स्नमिदं सृष्टमशेषं सच्चत्यच्छाभूत् परमात्मा स य एकः तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे वेदान्तैश्चाध्यात्मिकशास्त्रैश्च पुराणैः शास्त्रैश्चान्यैः सात्वतन्त्रैश्च यमीशं दृष्ट्वाथान्तश्चेतसि बुद्ध्वा विविशुर्यं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे श्रद्धा भक्ति ध्यान समाध्यैर्यतमानैः ज्ञातुं शक्यो देव इहैवाशु य ईशः दुर्विज्ञेयो जन्मशतैश्चापि विनातैः तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे
यस्यातर्क्यं स्वात्मविभूतेः परमार्थं सर्वं खल्वित्यत्र निरुक्तं श्रुतिविद्भिः तज्जादित्वादब्धितरङ्गामभिन्नं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे दृष्ट्वा गीता स्वक्षरतत्त्वं विधिनाजं भक्त्या गुर्व्या लभ्य हृदिस्थं दृशिमात्रं ध्यात्वा तस्मिन्नस्म्यहमित्यत्र विदुर्यं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे क्षेत्रज्ञत्वं प्राप्य विभुः पञ्चमुखैर्यो भुङ्क्तेजस्रं भोग्यपदार्थान् प्रकृतिस्थः क्षेत्रे क्षेत्रेऽस्मिन्दुवदेको बहुधास्ते तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे युक्त्यालोड्यव्यासवचांस्यत्र हि लभ्यः क्षेत्रक्षेत्रज्ञान्तरविद्भिः पुरुषाख्यः योऽहं सोऽसौ सोऽस्म्यहमेवेति विदुर्यं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे एकीकृत्यानेकशरीरस्थमिमं ज्ञं यं विज्ञाये हैव स एवाशु भवन्ति यस्मिन् लीनानेह पुनर्जन्म लभन्ते तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे द्वन्द्वैकत्वं यच्छमदु ब्राह्मणवाक्यैः कृत्वा शक्रोपासनमासाद्य विभूत्य योऽसौ सोऽहं सोऽस्म्यहमेवेति विदुर्यं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे योऽयं देहे चेष्टयितान्तः करणस्थः सूर्ये चासौ तापयिता सोऽस्म्यहमेव इत्यात्मैक्योपासनयायं विदुरीशं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे विज्ञानांशो यस्य सतशक्त्यधिरूढो बुद्धिर्बुध्यत्यत्र बहिर्बोध्यपदार्थान् नैवान्तस्थं बुध्यति यं बोधयितारं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे कोऽयं देहे देव इतीत्थं सुविचार्य
ज्ञाता श्रोता मन्तयिता चैष हि देवः इत्यालोच्य ज्ञांश इहास्मीति विदुर्यं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे को ह्येवान्यादात्मनि न स्यादयमेष ह्येवानन्दः प्राणिति चापानिति चेति इत्यस्तित्वं वक्त्युपपत्त्याश्रुतिरेषा तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे प्राणो वाहं वाक्श्रवणादीनि मनो वा बुद्धिर्वाहं व्यस्त उताहोऽपि समस्तः इत्यालोच्य ज्ञप्तिरिहास्मीति विदुर्यं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे नाहं प्राणो नैव शरीरं न मनोऽहं नाहं बुद्धिर्नाहमहङ्कार धियौ च योऽत्र ज्ञांशः सोऽस्म्यहमेवेति विदुर्यं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे सत्तामात्रं केवलविज्ञानमजं सत् सूक्ष्मं नित्यं तत्त्वमसीत्यात्मसुताय साम्नामन्ते प्राह पितायं विभुमाद्यं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे मूर्तामूर्ते पूर्वमपोह्याथ समाधौ दृश्यं सर्वं नेति च नेतीति विहाय चैतन्यांशे स्वात्मनि सन्तं च विदुर्यं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे वोतं प्रोतं यत्र च सर्वं गगनान्तं यो स्थूलानण्वादिषु सिद्धोऽक्षरसंज्ञः ज्ञातातोऽन्यो नेत्युपलभ्यो न च वेद्यः तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे तावत् सर्वं सत्यमिवा भाति यदेतत् यावत् सोऽस्मीत्यात्मनि योग्नो न हि दृष्टः दृष्टे यस्मिन् सर्वमसत्यं भवतीदं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे रागामुक्तं लोहयुतं हेम यथाग्नौ योगाष्टाङ्गैरुज्ज्वलितज्ञानमयाग्नौ दत्त्वात्मानं नं परिशिष्टं च विदुर्यं तं संसारध्वान्तविनाशं
ध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे यं विज्ञानज्योतिषमाद्यं सुविभान्तं हृद्यर्केन्द्वज्ञोकसमीड्यं तटिदाभं भक्त्याराध्ये हैव विशन्त्यात्मनि सन्तं तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे पायाद्भक्तं स्वात्मनि सन्तं पुरुषं यो भक्त्या स्तौतीत्याङ्गिरसं विष्णुरिमं माम् इत्यात्मानं स्वात्मनि संहृत्य सदैकः तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे तं संसारध्वान्तविनाशं हरिमीडे।